Spine straight. Close your eyes. Deep breath in and exhale. Deep breath in and exhale. Deep breath in. Hold it firm. Oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। प्राणान्नमो भगवते पुरुषाय तुभ्यम्। ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रभासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदाम्भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम्। प्रह्लादनारद पराशर पुण्डरीक व्यासम्बरीश शुकशौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातरः जुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां सेव करुणा सिन्धुः बोधितात्मा गुरुर्मम
तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We have begun with Canto 3. We finished first 4 chapters. We are in the 5th chapter. We have just read first 5 verses. We have to begin from 6th verse onwards. We haven't seen any meaning yet. So in the 5th chapter, first 5 verses. Yeah, I think when I will read that together, we will read it that time. And let's get along with the class because it's 15 minutes out already. So let's have all the volunteers raise hands. Rajamma has not joined because probably my reminder message didn't went. Is that so? Rajamma, please come. यथा पुनः स्वे खइदं निवेश्य यथा पुनः स्वेख इदं निवेश्य चेते गुहायां सनिवृत्तवृत्तिः शेते गुहायां सनिवृत्तवृत्तिः योगेश्वराधीश्वर एक एतत् योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यथासीत् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोऽसुराणाम् क्रीडन् विधत्ते द्विजगोऽसुराणाम् क्षेमाय कर्माण्यवतारभेदैः क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतान्नः मनो न तृप्यत्यपि शृण्वतान्नः सुश्लोकमौलेश्चरितामृतानि सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथः यैस्तत्त्वभेदैरधिलोकनाथः लोकान् लोकान् सह लोकपालान् लोकान् सकलोकपालान् अचीक्लृप्पद्यत्र हि सर्वसत्त्व निकाय भेदोऽधिकृतः प्रतीतः अचीक्लृप्पत्यत्र हि सर्वसत्त्वनिकाय भेदोऽधिकृतः प्रतीतः येन प्रजानामुतात्मकर्मरूपाभिधानाञ्च भिदां व्यधत्त येन प्रजानामुत कर्म येन प्रजानामुत आत्मकर्म रूपाभिधानाञ्च भिदां व्यधत्त नारायणो विश्वसृडात्मयोनिः नारायणो विश्वसृडात्मयोनिः एतच्च नो वर्णय विप्रवर्य एतच्च नो वर्णय विप्रवर्य
परावरेषां भगवन् व्रतानि परावरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमक्षुल्लसुखावहानाम् अतृप्नुमक्षुल्लसुखावहानाम् तेषामृते कृष्णकथामृतौघात् तेषामृते कृष्णकथामृतौघात् Good. These five. यता पुनः स्वेखैदं निवेश्य शेते गुहायां सनिवृत्तवृत्तिः योगेश्वराधीश्वर योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोसुराणाम् क्षेमाय कर्माण्यवतार भेदैः मनो न तृप्त्य शृण्वतान्नः चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथः लोकान् सह लोकपालान् असीक्लुरुपत्यत्र हि Don't say the r sound. अचीक्लुपत्यत्र हि सर्वसत्त्वं निकाय भेदोऽधिकृतः प्रतीतः येन प्रजानामुत येन प्रजानामुत आत्मकर्मरूपाभिधानां च भिदां व्यधत्त नारायणो विश्वशृङ्गात्मयो नारायणो विश्वसृडात्मयोनिः रेतच्छनो वर्णय विप्रवर्य परावरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् दीर्घ परोवरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नमक्षुल्लसुखावहानाम् तेषामृते कृष्णकथामृतौघात् Atrupnu makshulla. Ma is a dvitva because ksha is a kanjan. Atrupnu makshulla. Next. Little difficult verses. So all I think we can do one by one. So then you will not have this difficulty to remember. Kastrupnuyat tirthapadobhidhanat. कस्त्रुप्नुयातीर्थपदोभिधानात् सत्रेषु वसूरिभिरीड्यमाना यः कर्णनाडीं पुरुषस्य यातः भवप्रदाङ्गे हरतिञ्छिनत्ति Do this. कस्त्रुप्नुयातीर्थपदोभिधानात् सत्रेषु वसूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातः भवत्प्रदाङ्गे हरतिञ्छिनत्ति मुनिर्विवक्षुर्भगवद्गुणानाम् तथापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्य सुखानुवादैः यस्मिन् नृणां ग्राम्य सुखानुवादैः
मतिर्गृहीतानुहरेः कथाया मतिर्गृहीतानुहरेः कथायाम् सा श्रद्दधानस्य विवर्धमानाः सा श्रद्दधानस्य विवर्धमाना सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिवृतस्य हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु धत्ते समस्तदुःखात्ययमाशु धत्ते समस्तदुःखात्यय समस्तदुःखात्ययमाशु धत्ते कस्तृप्नुयातीर्थपदोऽभिधानात् सत्रेषु वसूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातः भवत्प्रदाङ्गे हरतिं मुनिर्विवक्षुर्भगवद्गुणानाम् सखापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्य सुखानुवादैः मतिर्गृहीता न हरेः कथायाम् No, not no. यस्मिन् नृणां ग्राम्य सुखानुवादैः मतिर्गृहीतानुहरेः कथायाम् सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु धत्ते ताञ्छोच्छोचानविदोऽनुशोचे ताञ्छोच्यशोचानविदोऽनुशोचे हरेः कथायां विमुखानघेन हरेः कथायां विमुखानघेन शृणोति देवो निमिषस्तु येषाम् क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथा वादगतिस्मृतीनाम् आयुर्वृथा वादगतिस्मृतीनाम् ताञ्छोच्यशोचानविदोऽनुशोचे हरेः कथायां विमुखानघेन क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथा वादगतिस्मृतीनाम् तदस्य कौशारवशर्मधातुः तदस्य कौशारवशर्मधातुः हरे कथामेव कथासु सारम् हरेः कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धः उद्धृत्य पुष्पेभ्य इवार्तबन्धः शिवायनः कीर्तयतीर्थकीर्तेः शिवाय नः कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्थे सविश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्यतिपूरुषाणि चकार कर्माण्यतिपूरुषाणि यानीश्वरः कीर्तयतानि मह्यम् यानीश्वरः कीर्तयतानि मह्यम् ततस्य कौशारवशर्मधातुः हरेः कथामेव कथासु सारम्
उद्धृत्य पुष्पेभ्य इवातबन्धः शिवाय नः कीर्तयतीर्थकीर्ते शिवाय नः कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थिति संयमार्थे कृतावतारः प्रगृहीत शक्तिः चकार कर्माण्यति पूरुषाणि यानीश्वरः कीर्तयतानि मह्यम्. Good. Thank you, Lalitama. Vidura said, but we'll start from that Shuka said so that we get the continuation of the chapter. Vidura, the foremost of the Kurus, whose heart was purified by devotion to the imperishable Lord Shri Krishna, approached the sage Maitreya of fathomless wisdom, who was staying at Haridwar, the gateway of the celestial river Ganga, so called because the river descends into the plains at this point, and gratified by his good disposition and other virtues, asked him the following questions. So Vidura is asking. Vidura said, people perform actions for the sake of happiness, but they neither attain happiness nor succeed in ending their sorrow thereby. On the other hand, they undergo suffering again and again as a result of those acts. Therefore, O worshipful sage, be pleased to tell me what is advisable under the circumstances. Beautiful. The blessed devotees of Lord Janardana move about in this world just in order to shower their grace on men who have through ill luck turned their face away from Sri Krishna and are given to unrighteousness and are therefore extremely miserable. Be pleased to point out to me, O foremost saint, that blessed path by following which people succeed in propitiating the Lord, who in his turn settles in their heart, purified by devotion, and bestows on them the most ancient wisdom, which brings with it the realization of truth. Kindly also tell me what kind of deeds are performed by the Lord, who is the ruler of the three worlds and absolutely independent, when he descends into the world of matter. How, though actionless, he brought forth this universe at the dawn of creation. How, having established it on a firm footing, he provides the means of subsistence for all created beings. And how, again, having withdrawn into the cavity of his heart and refraining from all activity, he retires into communion with his Yoga Maya. And finally, how having created this universe over and over again, entered it as the inner controller, the Lord of all masters of yoga, though one, appears in diverse forms. Also, recount to me the exploits that he performs as a mere sport for the well-being of the Brahmanas, the cows, and the gods in the course of his various avatars or descents into the world of matter. My mind does not feel sated, even though I go on hearing the nectar-like stories of Sri Krishna, the crest jewel of those enjoying fair renown. Pray further tell me, O chief of the Brahmanas, with what principles that suzerain Lord of all worlds created the different worlds and their guardian deities, as well as the dark regions lying beyond the mountain called Lokaloka, wherein appear all classes of beings entrusted with different duties, and how the self-existent Lord Narayana, the maker of the universe, endowed all created beings with a distinctive disposition, activity, form, and name. I have often heard, O worshipful sage, from the lips of sage Vyasa about the duties of the higher, twice born, as well as the lower classes of men. But I am now fed up with all other dharmas, conducive as they are to trivial joys, and find my sole delight in the stream of nectar that flows from the stories of Sri Krishna. As a matter of fact, who can be sated with the stories of Sri Krishna, whose feet are the abode of all sanctity, which are sung with the praise by seers like Narada in the assemblies of holy men like you? For entering the cavity of a man's ears through his stories,
The Lord cuts asunder the bond of attachment to his hope, which throws one into the whirlpool of metempsychosis. It was with the intention of recounting the Lord's virtues that your friend, the sage Krishna Dvaipayana Vedavyas, composed the Mahabharata. For even there, while apparently dwelling on the pleasures of sense, the mind of human beings is ultimately drawn towards the stories of Sri Hari. The attraction thus generated for the stories of Sri Hari, when it grows, creates aversion in the mind of a devout man for other things. Nay, it speedily puts an end to all the sorrows of the man who has tasted the joy flowing from the constant remembrance of Sri Hari's feet. I deplore those ignorant men who have a dislike for the stories of Sri Hari due to their sins and therefore deserve to be pitied even by the pitiable. The deity presiding over time cuts short every moment their allotted span of life, engaged as they are all the time in the idle talk, idle activities, and idle thought. Therefore, O Maitreya, son of Kusharu, friend of the afflicted, even as a bee gathers honey from the flowers, so we please to extract the essence of all the stories in the shape of the stories of Sri Hari, the bestower of blessedness and the abode of sacred renown, and relate the same to me for my good. Also, kindly recount to me the superhuman feats performed by the Lord when he descended into the world of matter, assuming his energy, known by the name of Maya, for the sake of creation, preservation, and resolution of the universe. Wow, lovely questions. So, answers would be so beautiful and in depth. Let's read the shlokas. विदुरवाच सुखाय कर्माणि करोति लोकः न तैः सुखं वान्यदुपारमं वा न तैः सुखं वान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णाद्विमुखस्य दैवात् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनम् भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिशवर्ग्मशन्नः संराधितो भगवान् येन पुंसाम् हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणम् करोति कर्माणि कृतावतारः यान्यात्मतन्त्रो भगवान् स्त्रियधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनः स्वेख इदं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोऽसुराणां क्षेमाय कर्माण्यवतार भेदैः मनो न तृप्यत्यपि शृण्वतान्नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथः लोकान् लोकान् सह लोकपालान् अचिक्लुपत्यत्र हि सर्वत्सत्त्वनिकाय भेदोऽधिकृतः प्रतीतः येन प्रजानामुत आत्मकर्मरूपाभिधानाञ्च भिदां व्यधत्त नारायणो विश्वसृणात्मयोनिः एतच्च नो वर्णय विप्रवर्य परावरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमक्षुल्ल सुखावहनाम् तेषामृते कृष्णकथामृतौधा कस्तृप्नुयात् तीर्थपदोभिधानात् सत्रेषु वः सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातः भवप्रदाङ्गे हरतिं छिनत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन् नृणाङ्ग्राम्य सुखानुवादैः मतिर्गृहीतानुहरेः कथायाम् सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिवृतस्य हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु धत्ते काञ्चोच्य शोचानविदोऽनुशोचे हरे कथायां विमुखानघेन
क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथा वादगतिः स्मृतीनाम् तदस्य कौशारव शर्म धातुः हरे कथामेव कथा सुसारम् उद्धृत्य पुष्पेभ्यैवार्तबन्धः शिवाय नः कीर्तय तीर्थकीर्तेः स विश्वजन्म स्थिति संयमार्थे कृतावतारः प्रगृहीत शक्तिः चकार कर्माण्यति पूरुषाणि यानीश्वरः कीर्तयतानि मह्यम्. This are going to come up. Radha Krishnanji. Shri Shuka Vacha. Shri Shuka Vacha. Sevam Bhagavan Prishtaha. Saevam Bhagavan Prishtaha. Tatra Kaushara Virmunihi. Kratra Kaushara Virmunihi. Pumsam Nishreyasarthena. Pumsam Nishreyasarthena tam. Sorry. 1, 2, 3, 4, 5, 6, 7. Pumsam Nishreyasarthena. Pumsam Nishreyasarthena. Tamaha Bahumanayan. Tamaha Bahumanayan. 1, 2, 4, 5, 6, 7, 8. No. Okay. Yes, that one verse. Yeah. Shri Shuka Vacha. Sa evam Bhagavan Prishtaha. Kshatra Kaushara Virmunihi. Pumsam Nishreyasarthena. Tamaha Bahumanayan. Sri Shuka continued. Questioned thus by Vidura for the supreme good of men, the worshipful sage Maitreya, the son of Kusharu, addressed him as follows, showing great honor to him. Shri Shuka Vacha Sevam Bhagavan Prishtaha Kshatra Kaushara Virmunihi Pumsan Nishreyasarthena Tamaha Bahumanayan. Maitreya Vacha Maitreya Uvacha. Sadhu Prishtan Tvaya Sadho Sadhu Prishtam Tvaya Sadho. Lokan Sadvanu Grunhata Logan Sadvanu Granhata. Kirtim Vitanvata Loke Kirtim Vidanvata Loke. Atmano Dhokshajatmanaha Atmano Dhokshajatmanaha. Naitachitran Tvai Kshattaha Naidachitran Tvai Kshattaha. Padarayana Viryaje Padarayana Viryaje. Grihito Grihito Nanya Bhavena. Yatvaya Haririshwaraha Yatvaya Haririshwaraha. Mandavya Shapad Bhagavan Mandavya Shabad Bhagavan. Praja Sanyamano Yamaha Praja Sayyamano Yamaha. Dhatuhu Kshetre Bhujishyayam Braduhu Kshetre Bhujivyayam. Bhujishya Braduhu Kshetre Bhujishyayam. Correct. Jata Satyavati Sudat Jada Satyavati Sudan. Bhavan Bhagavato Nityam Bhavan Bhagavato Nityam. Sammatasanugasya cha Sammadasanugasya cha. Yasya Jnanopadeshaya Yasya Jnanopadeshaya. Madishad Bhagavan Vrajan
मादिशद्भगवान् व्रजन् अथ ते भगवल्लीलाः अथ ते भगवल्लीलाः योगमायोपबृंहिताः योगमायोपबृंहिता योग योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्थाः विश्वस्तित्युद्भवा विश्वस्तित्युद्भवातार्ताः विश्वस्थित्युद्भवान्त स्थिति भवान् उद्भवन अन्त भवान् विश्वस्थित्युद्भवान्तार्थाः विश्वस्तित्युद्भवान्तार्ताः विश्वस्थित्युद्भवान्त ओके भवान् वर्णयाम्यनुपूर्वशः वर्णयाम्यनुपूर्वशः Good. These 5 verses. मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं विदन्वदा लोके आत्मनो धोक्षजात्मनः नैदच्चित्रं त्वयि क्षत्तः बादरायण वीर्यजे गृहीतोऽन्य गृहीतो गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद् भगवान् प्रजाः संयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुदात् भवान् भगवतो नित्यं सम्मतः सानुगम्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अथ ते भगवल्लीलाः योगमायोपबृंहिताः विश्वस्तित्युद्भवन्तार्ताः वर्णयाम्यनुपूर्वशः Maitreya said, O pious Vidura, you have put mankind under a deep obligation by asking me this excellent question. Your mind is already fixed on the Lord, who is beyond sense perception, and your fame will thus be spread far and wide in this world. Vidura, it is not to be wondered at that you should have thus captivated Sri Hari, the Lord of the universe, by your exclusive devotion. Begotten as you are by no less a personage than the sage Badarayana. You are no other than the worshipful Yama, the punisher of all creatures, descended as a result of the imprecation pronounced by the sage Mandavya from the loins of the sage Vyasa, son of Satyavati, through the maid servant and concubine of latter's diseased uterine brother, Vichitravirya, who was also born of Satyavati. Moreover, you are ever beloved of the Lord as well as of his devotees. That is why, while departing from this world, the Lord commanded me to teach you wisdom. I, therefore, now proceed to recount in due order the Lord's pastimes unfolded by his Yoga Maya, wonderful divine potency, for the creation, preservation, and destruction of the universe. मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो धोक्षजात्मनः नैतच्चित्रं त्वयि क्षप्तः बादरायण वीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः पाण्डव्यशापाद् भगवान् प्रजा संयमनो यमः भ्रातुः क्षेत्रे भुजिष्याय जातः सत्यवती सुता भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अथ ते भगवल्लीलाः
योगमायोपबृंहिताः विश्वस्थित्युद्भवाप्तार्थाः वर्णयाम्यनुपूर्वशः. We'll do set of five verses. भगवानेक आसेदम् भगवानेक आसेदम् अग्र आत्मात्मनां विभुः अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः नानामत्युपलक्षणः स वा एष तदा द्रष्टा स वा एष तदा द्रष्टा नापश्यदृश्यमेकराट् नापश्यत् दृश्यमेकराट् मेने सन्तमिवात्मानम् मेने सन्तमिवात्मानम् सुप्तशक्तिरसुप्तदृक् सुप्तशक्तिरसुप्तदृक् सा वा एतस्य सन्द्रष्टुः सा वा एतस्य सन्द्रष्टुः शक्तिः सदसदात्मिका शक्तिः सदसदात्मिका माया नाम महाभाग माया नाम महाभाग ययेदन्निर्ममे विभुः ययेदन्निर्ममे विभुः कालवृत्त्या तु मायाया कालवृत्त्या तु मायायाम् गुणमय्यामधोक्षजः गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् वीर्यमाधत्त वीर्यवान् ततो भवन्महत्तत्त्वम् ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थम् विज्ञानात्मात्मदेहस्थम् विश्वं व्यञ्जं स्तन्मोनुदः विश्वं व्यञ्जंस्तमोनुदः These five. भगवानेक आसेदम् अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा द्रष्टा नापश्यदृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक् सा वा एतस्य सन्द्रष्टुः शक्तिसदसदात्मिका माया नाम महाभाग ययेदन्निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थम् विश्वं व्यज्यंस्तमोनुदः Vyanjam. sorry विश्वं व्यञ्जं विश्वं व्यञ्जंस्तमोनुदः Correct. सोऽप्यंश गुणकालात्मा सोऽप्यं सगुणकालात्मा भगवद्दृष्टिगोचरः भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा आत्मानं व्यकरोदात्मा विश्वस्यास्य सिसृक्षया विश्वस्यास्य सिसृक्षया महत्तत्त्वाद् विकुर्वाणात् the ending
महत्तत्त्वाद्विकुर्वाणात् कुर्वाण तो ending. अहं तत्त्वं व्यजायत. अहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा. कार्यकारणकर्त्रात्मा करेक्ट. भूतेन्द्रियमनोमयः. भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च. वैगारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा. तामसश्चेत्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणात् तो ending. अहं तत्त्वाद्विकुर्वाणात् मनोवैकारिकादभूत्. मनोवैगारिकादभूत् वैकारिकाश्च ये देवाः. वैकारिकाश्च ये देवाः अर्थाभिव्यञ्जनं यतः. अर्थाभिव्यञ्जनन् अर्थाभिव्यञ्जनं व्यञ्जनं यतः व्यञ्जनं यतः because here is the anuswara yakara. तैजसानीन्द्रियाण्येव. तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च. ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिः. तामसो भूतसूक्ष्मादिः यतः खल्लिङ्गमात्मनः. यदः यदः कङ्लिङ्गमात्मनः कालमायांशयोगेन. कालमायांशयोगेन भगवद्वीक्षितन्नभः. भगवद्वीक्षितन्नभः नभसोऽनुसृतं स्पर्शम्. नभसोऽनुसृतं स्पर्शम् विकुर्वन्निर्ममेनिलम्. विकुर्वन्निर्ममेनिलम् These five. सोऽप्यं सगुणकात्मा सोऽप्यं सगुणकात्मा भगवद्दृष्टिगोचरः आत्मानं व्यक्करोदात्मा विश्वस्यास्य सुसृक्षया महत्तत्त्वाद्विकुर्वाणात् तत्त्वं व्यजाय अहं तत्त्वं व्यजायत कार्यकारणकर्तात्मा कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैगारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणात् मनोवैगारिकादभूत् वैगारिकाश्च ये देवाः अर्थाभिव्यञ्जनयतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो सूक्ष्मादिः यदः कं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितन्नभः नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममेनिलम् Very good. Last 5. Anilopi vikurvanaha.
अनिलो विविगुर्वाणः नभसोरुबलान्वितः नभसोरुबलान्वितः ससर्ज रूपतन्मात्रम् ससर्जरूपतन्मात्रम् ज्योतिर्लोकस्य लोचनम् ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितम् ज्योतिः अनिलेनान्वितं ज्योतिः विकुर्वत्परवीक्षितम् विगुर्वत्परवीक्षितम् आधत्ताम् घोरसमयम् आदत्ताम्भोरसमयम् कालमायांशयोगतः कालमायांशयोगतः ज्योतिषाम्भोनुसंसृष्टम् ज्योतिषाम्भोनुसंसृष्टम् विकुर्वद्ब्रह्मवीक्षितम् विगुर्वद्ब्रह्मवीक्षितम् महीङ्गन्धगुणामाधात् महीं गन्धगुणामाधात् गुड् कालमायांशयोगतः कालमायांशयोगतः भूतानान्नभ आदीनाम् भूतानां नभ आदीनाम् यद्यद्भव्यावरावरम् यद्यद्भव्यावरावरम् तेषाम् परानुसंसर्गात् तो एण्डिङ्ग् तेषां परानुसंसर्गात् यथा सङ्ख्यम् गुणान् विदुः यथा संख्यं गुणान् विदुः एते देवः कलाविष्णोः एते देवः कला विष्णोः कालमायांशलिङ्गिनः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः नानात्वात् स्वक्रियानीशाः क्रियानीशाः प्रोचुः प्राञ्जलयो विभुम् प्रोजुः प्राञ्जलयो विभुम् अनिलो विविगुर्वाणः नभः सोरुबलान्वितः ससर्जरूपतन्मात्रम् ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिः विगुर्वत्परवीक्षितम् आदत्ताम्भोरसमयम् कालमायांशयोगतः ज्योतिषाम्भोनुसंसृष्टम् विगुर्वद्ब्रह्मवीक्षितम् महीं गन्तगुणामादात् कालमायांशयोगतः भूतानां नभ आदीनां यद्यद्भव्यवरावरं तेषां परानुसंसर्गात् यदा सख्यं गुणान् विदुः सङ्ख्यम् sorry, यदा यदा सख्यं not संख्य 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 सख्य संख्य संख्य यदा सङ्ख्यं गुणान् विदुः एते देवाः कला विष्णोः काल काल कार्यमायांशलिङ्ग not कार्य काल एते देवाः कला विष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोजुः प्राञ्जलयो विभुम् Thank you, Radha Krishnan ji.
Yes, sometimes Bhagavatam is like that. It is very tiring because the Sanskrit is little tough. Let's see. Huh. Before creation, this universe existed in no other form than the Lord, who is the very self and the ruler of all the jivas. Each word, each line needs to be underlined, mark it, put all attention. Beautiful verses are there. So focus on the meaning now. Before creation, this universe existed in no other form than Lord. Underline that. The Spirit did not appear then in the form of many, a subject and object, for it was His will that He should remain alone. He cast His eyes all around, but failed to perceive any object, for He shone all alone at that time. He felt as though He were non existent, for all His powers lay dormant, although His consciousness was wide awake. It is this energy of all perceiving Lord in the form of search for an object that is called Maya, which is the nature of both cause and effect. It was with the help of this Maya, O blessed Vidura, that the Almighty Lord created this universe. When the equilibrium of the three gunas constituting this Maya was disturbed by force of time, the transcendented Lord, who is spiritual in essence, placed therein as Purusha, who is his own fragment, his seed in the form of Chidabhasa, the Jiva. From this unmanifest Maya of Prakriti, impelled by time, was evolved the Mahat Tattva, the principle of cosmic intelligence, which, as the dispeller of was evolved, the Mahat Tattva, the principle of cosmic intelligence, which, as the dispeller of darkness in the form of ignorance, is of the nature of understanding and is capable of manifesting the universe existing in itself in subtle form. Subject to the Chidabhasa Jiva, the three gunas constituting Maya and time, this Mahat, when it fell within the range of Lord's vision, transformed itself with the intention of creating this universe. From the Mahat Tattva, as it underwent transformation, was evolved the principle of Aham, the ego, which, being of the nature of Adhibhuta, Adhyatma, and Adhidaiva, is the cause of the five gross elements, the Indriyas, the five senses of perception and five organs of action, and the mind. Ahankara, the ego, is of three kinds: Vaikarika, Sattvic, Taijasa, Rajasic, and Tamasic. From the Sattvic ego, as it underwent transformation, sprang up the mind, as well as the deities presiding over the senses, who are all of Sattvic type, revealing as they do the objects of senses. The senses of perception, as well as the organs of action, are evolutes of Rajasic ego alone, whereas from the Tamasic ego was evolved the source of the other subtle elements, that is sound, etc. And this latter, again, is the cause of ether, which, by virtue of all pervasiveness, serves as an illustration of the spirit Brahma. When ether came within the range of Lord's vision, along with time, Maya and the Jiva, they combined to produce the sensation of touch. And this latter, as it underwent transformation, evolved the air. The most powerful air, even as it underwent transformation, combined with ether to produce the sensation of color, and from color was evolved the fire, the illuminator of the world. Fire, when it came within the range of Lord's vision and underwent transformation, combined with air as well with the time, Maya and Jiva to produce water, which is the evolute of taste. Water, when it came within the sight
of the all-perceiving Brahma and underwent transformation, combined with fire as well as with time, Maya, and the Jiva to evolve the earth, which has order for its special characteristic. Of the elements, beginning with the ether, that is ether, air, fire, water, and earth, O blessed Vidura, the later in evolution, the elements, the larger number of qualities it should be understood to possess. For every effect naturally inherits the characteristics of its cause along with its own characteristic. The deities presiding over the Mahat and other categories, sharing as they do the characteristics of time, Maya, and the Jiva, that is, transformation, distraction, and consciousness, are rays of Lord Vishnu himself. But when they were unable to do their work of creating the universe because of their heterogeneity and lack of coordination, they prayed to the Almighty Lord with joined palms. Beautiful. More than this clarity, there is nowhere we will get from such a basic thing. So please do read that part again. We have daily Gita starting in 10 minutes. So we will be doing some verses because Sajiv ji has to have his turn. I will do the chanting of this verse later if we have time or in the next session. Let Sajiv ji finish the verses. If we have time, we'll see the meaning now. Otherwise, you will do the homework of reading. And in the next class, we will read it in the class. Okay. So Sajiv ji, come for the next verses. We'll try a maximum to complete. Daily Gita can exceed beyond 10:15 Singapore time already. Deva Uchuhu Deva ऊचुः Namamate Deva Padaravindam नमामते देवपदारविन्दम् Prapannatapopashamatapatram प्रपन्नतापोपशतशमातपत्रम् Yanmulaketa Yatayonjasoru यन्मूलकेतायतयन्योऽञ्जसोरु Samsara Dukkham Bahirukkshipanti संसारदुःखं बहिरुत्क्षिपन्ति Bhataryadasmin Bhavaisha Jivaha धातार्यदस्मिन् भव ईश Dhatarya जीवाः Not dhata, dhatarya धातर्यदस्मिन् भव ईश जीवाः Tapatrayenopahatana Sharma तापत्रयेणोपहता न शर्म Atmallabhatte Bhagavam Stavangri आत्मल्लभन्ते भगवंस्तवाङ्घ्रि Chayam Savidyamata Ashrayema छायां सविद्यामत आश्रयेम Margantiyatte Mukhapadmanidaihi मार्गन्ति यत्ते मुखपद्ममीढैः Chandasuparnairushayo Vivikte छन्दस्सु पर्णैरिषयो विविक्ते Yasyaghamarshod यस्याघमर्षोदसरिद्वरायाः Padam Padam Tirtha Padah Prapannaha पदं पदं तीर्थपदः प्रपन्नाः Yachraddhaya Shrutavatya Cha Bhaktya यच्छ्रद्धया श्रुतवत्या च भक्त्या Samrujyamane Hridaye Vadhaya संमृज्यमाने हृदये वधाय Jnanena Vairagyabalena Dhiraha ज्ञानेन वैराग्यबलेन धीराः Brajem TatteGhrisarojapeetham व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् Vishwasya Janmasthiti Sanyamarthe
विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजन्ते कृतावतारस्य पदाम्बुजन्ते व्रजेम सर्वे शरणं यदीश व्रजेम सर्वे शरणं यदीश मृतं प्रयच्छत्यभयं स्वपुंसाम् स्मृतं प्रयच्छत्यभयं स्वपुंसाम् These 5 verses. देवाऊचुः नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोऽञ्जसोरु संसारदुःखं बहिरुक्षिपन्ति धातर्यदस्मिन् भव ईशजीवाः तापत्रयेणोपहता न शर्म आत्मल्लभन्ते भगवंस्तवाङ्घ्रिः छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मिनीडैः छन्दः सुपर्णैरिषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन Jnanena, not धीरा janena. ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजन्ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसाम् यत्सानुबन्धे सति देहगेहे यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणाम् ममाहमित्युढर्धुराप्रग्रहाणाम् पुंसां सुदूरं वसतोऽपि पुर्याम् पुंसां सुदूरं वसतोऽपि पुर्याम् भजेम तत्ते भगवन्पदाब्जम् भजेम तत्ते भगवन्पदाब्जम् तान्वैह्य सद्वृत्तिभिरक्षिभिर्ये तान्वैह्यसद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश पराहृतान्तर्मनसः परेश अथो न पश्यन्त्युरुगाय नूनम् अथो न पश्यन्त्युरुगाय नूनम् ये ते पदन्यासविलासलक्ष्म्याः ये ते पदन्यासविलासलक्ष्म्याः मानेन ते देवकथासुधायाः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये प्रवृद्धभक्त्या विशदाश्रयाये वैराग्यसारं प्रतिलभ्य बोधम् वैराग्यसारं प्रतिलभ्य बोधम् यथाञ्जसान्वीयुरकुण्ठधिष्ण्यम् यथाञ्जसान्वीयुरकुण्ठधिष्ण्यम् तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठा तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् त्वामेव धीराः पुरुषं विशन्ति त्वामेव धीरा पुरुषं विशन्ति तेषां श्रमस्यान्न तु सेवयाते
तेषां श्रमस्यानत्तु सेवयाते. Padmaji, can you put in Daily Gita that we are joining soon, 5 minutes late in Daily Gita chanting? यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जं तान्वैह्यसद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश अथो न पश्यन्त्युरुगाय नूनं ये ते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्ठदिष्ण्यं तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीरा पुरुषं विशन्ति तेषां श्रमस्यानतु सेवयाते. Sorry, Sajidji. For your next 4 verses, next week you can please continue to complete it. We'll pause now because in Singapore it will get late and we have got 10 and 11 chapter to do today, so it's going to take time. As a homework, you all can read the meaning, but we will take it up in the class next week. We'll complete the balance 4 verses as well. We'll do the reading of previous verses as well. Complete the chapter and then go to the next chapter. I tried my best, but we can't delay. If it was other class, then it is okay on the regular time of Daily Gita, but 10:20 is too late. I mean, it's going to be 11 o'clock for Singapore by the time they finish. Let's pause for today. We haven't completed his chapter, but he wants us to revisit because it's very crucial. We savor the chapter next week. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Hari Om everyone. Thank you for joining. Please join next Friday to complete it. Hari Om. Thank you. Yes. Thank you. Thank you, Varsha ji. Hari Om. Hari Om.